आज हमको बहुत अच्छा लगा। स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। यौनशोषणारोपैः आवृत्तः प्रज्वल रेवन्ना इत्यसौ विशेषान्वीक्षणदलेन जातः निगडितः। अद्य सम्बद्धे कर्णाटकन्यायालये असौ भवेत् उपस्थापितः। विभवकुमारस्य न्यायिकनिगडनावधिः भवेत् अद्य समाप्तः। 30 हजारी इत्याख्ये न्यायालये भवेत् असौ दिल्ल्यारक्षिबलेन उपस्थापितः। निगडनं विरुध्य विभवकुमारस्य याचिकामाश्रित्य दिल्ल्युच्चन्यायालयेन भवेत् वादश्रवणम्। देशे क्वचित् अतीवातपस्थितिः क्वचिच्च वृष्टेः अधिकता। बिहारराज्यस्य औरंगाबाद जनपदे निदाघलहर्या 12 जनाः मृताः। अपरत्र केरलराज्यस्य 14 जनपदेषु वृष्टेः आधिक्याद् उच्चसञ्चेतनास्थितेः ख्यापनम्। तत्र मणिपुरे अपि जलप्लवदुस्थितिः। 800 जनाः सुरक्षितस्थलानि यावत् प्रापिताः। डोनाल्ड ट्रम्प इत्येषः अस्ति सङ्कटापन्नः। सूचनागोपनसम्बद्धेषु धनप्रदानप्रकरणपरेषु सर्वेषु 34 वादेषु असौ दोषी अस्ति। अपराधाय दोषित्वेन उद्घुष्टः तादृशः एषः प्रथमः संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः अस्ति। भारतस्य त्रिषा जॉली गायत्री गोपीचंद इत्यनयोः युगलम् अद्य सिंगापुर ओपन प्रतियोगितायाः उपान्त्यचक्रे क्रीडेत्। अन्तिमाष्टके भारतीययुगलं कोरिया देशीयं क्रीडायुगलं सम्मुखीकुर्यात्। अथ वार्ताः विस्तरेण। यौनशोषणारोपैः आवृत्तः प्रज्वल रेवन्ना इत्यसौ विशेषान्वीक्षणदलेन ह्यः निशीथे आरक्षिबलेन निगडितः जातः। ध्यातव्यं यत् तद्विरुद्धाः अनेके यौनशोषणप्रकरणानाम् आरोपाः सन्ति। तावद् अद्य सम्बद्धे कर्णाटकन्यायालये असौ उपस्थापितः भवेत्। स्वाति मालीवाल विरुद्धम् आरोपितस्य विभवकुमारस्य न्यायिकनिगडनावधिः अद्य समाप्तः जायते। 30 हजारी इत्याख्ये न्यायालये असौ दिल्ल्यारक्षिबलेन उपस्थापितः भवेत्। निगडनं विरुध्य तावत् विभवकुमारस्य याचिकामाश्रित्य दिल्लीस्थिते उच्चन्यायालये अद्य वादश्रवणं भवेत्। लोकसभानिर्वाचनक्रमः अन्तिमस्तरं प्रति वर्धते। गतसायं लोकसभानिर्वाचनपरः प्रचारः समाप्तः जातः। प्रचारस्य अन्तिमदिवसे सर्वेषां दलानां शीर्षस्तरीयाः नेतारः पूर्णबलेन विभिन्नस्थलेषु जनसभाः विहितवन्तः। सप्तमाय अन्तिमाय च चरणाय जून मासस्य आरम्भिके दिवसे 57 आसनेषु मतदानं भविष्यति। अन्तिमचरणे आहत्य 4,900 प्रत्याशिनः निर्वाचनरणे सन्ति। अन्तिमचरणे मतदानाय एनडीए इत्येतस्याः संयुतेः अथ च विपक्षिदलानां नेतारः पूर्णशक्त्या प्रचारं कृतवन्तः। अन्तिमचरणे जून मासस्य प्रथमदिनाङ्के प्रधानमन्त्रिणः नरेन्द्रमोदिनः वाराणस्यासने अपि मतदानं भविष्यति। तत्रैव पश्चिमबङ्गालराज्ये ममता बनर्जी इत्यस्याः भ्रातृव्यस्य अभिषेक बनर्जी इत्यस्य डायमण्ड हार्बर इत्यासने मतदानं भविष्यति। तत्रैव बिहारराज्ये लालू प्रसाद यादवस्य पुत्री मीसा भारती इत्येतस्याः पाटलिपुत्रासने मतदानं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी वाराणसी क्षेत्रस्य प्रथमक्रमिकान् मतदातॄन् प्रति एकं पत्रं लिखितवान्। एतस्मिन् पत्रे प्रधानमन्त्री युवमतदातृभ्यः मतदानाय अध्यर्थितवान्। आङ्किकीयकलनानुसारं वाराणस्यां सार्धैक-30,000 मतदातारः प्रथमवारं मतदानं करिष्यन्ति। प्रधानमन्त्री तावत् पत्रे लिखितवान् यत् नमस्कारः,
भारतस्य प्रधानसेवकरूपेण भवतां च सांसदरूपेण सगर्वं सविश्वासं च भवद्भ्यः लिखनस्मि। भवन्तः ऐषमः लोकसभानिर्वाचने प्रथमवारं स्वमताधिकारस्य प्रयोगं करिष्यन्ति। अहं भवतः सर्वान् वर्धापयामि। लोकतन्त्रस्य प्रक्रियायां भागग्रहणस्य एषः अवसरः सौभाग्यप्रदः अस्ति। यः हि राष्ट्रनिर्माणे भवतां भूमिकां सुनिश्चितां करिष्यति। यतः लोकतन्त्रं न केवलं शासनस्य किञ्चन रूपमात्रमस्ति, अपि तु अस्माकं स्वतन्त्रतायाः आधारशिला अपि अस्ति। पत्रस्य अन्ते प्रधानमन्त्री लिखितवान् यत् निर्वाचनप्रक्रियायां भागग्रहणाय भवतां प्रतिबद्धतायै अहं धन्यवचांसि प्रकटयामि। आयान्तु वयं सर्वे मिलित्वा मतदानं कुर्याम, अथ सुदृढस्य विकसितस्य इतोपि समावेशिनः च भारतस्य निर्माणं कुर्याम इति। अग्निकुल कॉस्मॉस इत्येतेन दलेन गतदिवसे प्रातः सपाद 7 श्रीहरिकोटा नगरस्थायाः इस्रो इत्येतस्याः संस्थायाः सतीश धवनान्तरिक्षानुसन्धानकेन्द्रात् प्रथमः 3D इति प्रविधिना मुद्रितः उपग्रहः अग्निबाण इति सफलतया प्रक्षेपितः। एतत् भारतस्य द्वितीयं निजप्रक्षेपास्त्रप्रक्षेपणमस्ति। इतः पूर्वं स्काईरूट एरोस्पेस इत्येतेन प्रथमं विक्रम S इति उपकक्षीयं प्रक्षेपास्त्रं प्रक्षेपितमासीत्। अग्निबाण इति द्विचरणपरं पूर्णतया विन्यासयोग्यं प्रक्षेपणवाहनमस्ति। यदि 700 किलोमीटर परिमितकक्षायां 300 किलोग्राममितं भारयुतं सामग्रीजातं प्रेषयितुं शक्नोति। एतस्मिन् प्रक्षेपास्त्रे अर्धप्रकृतिपरायाः क्रायोजेनिक् प्रणाल्याः उपयोगः भवति, यत्र च वातेन्धनद्रवप्रणोदकादीनि संयोजितानि भवन्ति इति। दिल्ल्यां प्रवर्तमाने अतीवातपे जलसङ्कटमपि वर्धितं दरीदृश्यते। अनेकेषु क्षेत्रेषु एतां स्थितिमालक्ष्य आक्रोशः अपि दृश्यते। देशस्य राजधान्यां दिल्ल्यां मानाङ्काद् अधिकोष्णता अनुभूयते एव। नवदिल्ली, यत्र मुख्यमन्त्री अरविन्द केजरीवालः स्वयं विधायकः अस्ति, अत्र जलकोषयानागमनात् परं जनाः यानस्य पृष्ठतः जलं पूरयितुं धावन्तः दृश्यन्ते। तत्र च जनसमूहः वाहनेषु आरुह्य अपि जलसङ्कटं स्वयं दूरीकर्तुम् आलक्ष्यन्ते। एतन्मध्ये बह्व्यः व्याकुलाः महिलाः दिल्ली प्रशासनविरुद्धं केजरीवालविरुद्धं च प्रदर्शनं कृतवत्यः। यदा केजरीवालः कारागृहे आसीत् तदा सः दिल्ल्याः जनेभ्यः जलसमस्याः निवारणाय ततः एव पत्राणि लिखितवान् आसीत्। अद्य केजरीवालः यदा बहिः अस्ति, किन्तु दिल्ल्याः जनाः जलाभावात् त्रस्ताः एव सन्ति। मद्यनीतिगते प्रवञ्चनाप्रकरणे मनीष सिसोदिया इत्यसौ राउज़ एवेन्यू इत्याख्यात् न्यायालयात् पुनरपि अनुकम्पां न प्राप्तवान्। मनीष सिसोदिया इत्यस्य दृश्यश्रव्यमाध्यमेन राउज़ एवेन्यू न्यायालये गतदिने उपस्थितिरासीत्। न्यायालयेन च तदीयं न्यायिकनिग्रहणं जुलै मासस्य 6 दिनाङ्कं यावत् उद्घोषितम्। अवधातव्यं यत् दिल्ली मद्यनीतिगते प्रवञ्चनाप्रकरणे मनीष सिसोदिया इत्यस्य निगडनं विगतवर्षे जातमासीत्। असौ निरस्तायाः दिल्ली मद्यनीतेः प्रसङ्गे आरोपी अस्ति। केन्द्रीयाभिकरणैः एतस्य प्रकरणस्य अन्वीक्षणं प्रवर्तमानम् अस्ति। राष्ट्रीय बालाधिकार संरक्षणायोगेन बालश्रमविरुद्धं बृहन् पदक्षेपः विहितः। आयोगेन 57 बालकाः पशुवधशालातः मोचिताः। आयोगेन आरक्षिदलेन च संयुक्तरूपेण उत्तरप्रदेशस्य गाजियाबादस्य मसूरीक्षेत्रे यासीन कुरैशी इत्यस्य अन्ताराष्ट्रियकृषिखाद्यसमवायस्य पशुवधशालायाम् अन्वीक्षणाचरणं विहितम्। कार्याचरणावधौ तत्र कार्यं कुर्वन्तः 57 बालकाः मुक्ताः अभवन्, येषु 31 बालिकाभिः 26 बालकैः च सह दिव्याङ्गबालाः अपि आसन्। एते बालकाः बिहारतः पश्चिमबङ्गालात् च आनीताः आसन्। एतत् कार्याचरणं मिशन् मुक्ति इति संस्थानुरोधात् परं विहितम् अभवत्। संयुक्तराज्य अमेरिकादेशस्य न्यूयार्क नगरस्य
नासाउ काउण्टी इत्येतस्य स्थलस्य आयुक्तः सूचितवान् यत् सुरक्षाकर्मचारिणः ISIS इति आतङ्किसङ्घटनस्य सम्भाव्यम् आक्रमणं मनसि निधाय व्यवस्थां कुर्वन्ति। आगामि 20-20 क्रिकेट् स्पर्धायां व्यवधानं न भवतु एतदर्थं तत्र व्यापकोपायाः आश्रीयमाणाः सन्ति। स्पर्धावधौ सर्वत्र सुरक्षाकर्मचारिणः उपस्थिताः भविष्यन्ति इति आरक्ष्याधिकारी असूचयत्। न्यूयॉर्क नगरस्य गवर्नर पदासीनया कैथी होचुल इत्यनया अपि एतस्मिन् विषये प्रतिक्रिया दत्ता। तया उक्तं यत् न्यूयॉर्क गतम् आरक्षिदलं सुरक्षावर्धनाय निर्दिष्टमस्ति। ज्ञातव्यमस्ति यत् भारत-पाकिस्तान-देशयोः क्रिकेट् क्रीडापरा चिरपरिचिता स्पर्धा जून् मासस्य 9 दिनाङ्के भवेत्। न्यूयॉर्क क्रिकेट् क्रीडाङ्गणस्य क्षमता तावत् 30,000 जनानामस्ति। T20 वर्ल्ड कप इत्येतस्याः प्रतियोगितायाः आरम्भः जून् मासस्य 1 दिनाङ्के भारत-बाङ्ग्लादेशयोः मध्ये क्रीडिष्यमाणया स्पर्धया भविष्यति इति। उत्तरप्रदेशे लोकसभानिर्वाचनस्य सप्तमक्रमपराय अन्तिमाय च चरणाय मतदानं जून् मासिके 1 दिनाङ्के भविष्यति। एतस्मिन् अवधौ केन्द्रीयगृहमन्त्री अमितशाहः सपत्नीकः वाराणसीं प्राप्य तत्र श्रीकाशीविश्वनाथमन्दिरे दर्शनं पूजां च अनुष्ठितवान्। उपराष्ट्रपतिः जगदीप धनखडवर्यः नैनीतालजनपदस्थिते कैंचीधाम इत्यत्र सम्प्राप्य बाबा नीम करौली महाराजानां दर्शनपुरस्सरं पूजादिकम् अनुष्ठितवान्। मन्दिरसमित्या प्रशासनेन च उपराष्ट्रपतये महाराजस्य मूर्तिं प्रदाय तदीयं स्वागतं कृतम्। अर्चनाक्रमे उपराष्ट्रपतिः देशस्य सर्वविधसुखाय शान्तये समृद्ध्यै च प्रार्थनाम् अकरोत्। पत्रकारैः सह वार्तां कुर्वन् असौ उक्तवान् यत् कैंचीधाम इत्यत्र आगत्य भावाभिभूतः अस्मि। डेमोक्रेटिक रिपब्लिक ऑफ कांगो इत्यत्र सेवारतायै भारतीय सैन्य शान्तिरक्षकदलसम्बद्धायै मेजर राधिका सेन इत्येतस्यै मिलिटरी जेंडर एडवोकेट ऑफ द ईयर अवार्ड इति प्रथितः पुरस्कारः आप्तः। संयुक्तराष्ट्रमहासचिवेन सा सर्वेषां प्रेरणाभूता उक्ता। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।